हरिः ओम श्री गुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 35 श्लोक 3. त्वत् वार्ता आकर्णन् त्वद्वार्ता आकर्णन् त्वद्वार्ताकर्णन् त्वद्वार्ताकर्णन् उद्यत् गरुत् उरु जव उद्यत् गरुत् उरु जव उद्यत् गरुतुरु जव उद्यत् गरुदुरु जव त्वद्वार्ताकर्णनोद्यत् गुरुदुरु जव त्वद्वार्ताकर्णनोद्यत् गुरुदुरु जव सम्पाति सम्पाति वाक्य सम्पाति सम्पाति वाक्य त्वद्वार्ताकर्णनोद्यत् गुरुदुरु जव सम्पाति सम्पाति वाक्य त्वद्वार्ताकर्णनोद्यत् गुरुदुरु जव सम्पाति सम्पाति वाक्य प्रोक्तीर्ण अर्णोधिः अन्तर्नगरी प्रोक्तीर्ण अर्णोधिः अन्तर्नगरी प्रोक्तीर्णार्णोधिरन्तर्नगरी प्रोक्तीर्णार्णोधिरन्तर्नगरी जनकजां वीक्ष्य दत्वा अङ्गुलीयं दत्वाङ्गुलीयं प्रोक्तीर्णार्णोधिरन्तर्नगरी जनकजां वीक्ष्य दत्वाङ्गुलीयं प्रोक्तीर्णार्णोधिरन्तर्नगरी जनकजां वीक्ष्य दत्वाङ्गुलीयम् त्वद्वार्ताकर्णनोद्यत् गुरुदुरु जव सम्पाति सम्पाति वाक्य प्रोक्तीर्णार्णोधिरन्तर्नगरी जनकजां वीक्ष्य दत्वाङ्गुलीयम् त्वद्वार्ताकर्णनोद्यत् गुरुदुरु जव सम्पाति सम्पाति वाक्य प्रोक्तीर्णार्णोधिरन्तर्नगरी जनकजां वीक्ष्य दत्वाङ्गुलीयम् प्रक्षुद्य उद्यानं प्रक्षुद्य उद्यानं प्रक्षुद्योद्यानं प्रक्षुद्योद्यानम् अक्षक्षपणचणरणः अक्षक्षपणचणरणः प्रक्षुद्योद्यानमक्षक्षपणचणरणः प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोडबन्धः दश आस्यं प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोडबन्धो दशास्यम् प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोडबन्धो दशास्यम् दृष्ट्वा प्लुष्ट्वा च लङ्कां दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते प्रक्षुद्योद्यानमक्षक्षपणचणरणः
सोढबन्धो दशास्यम् दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वद्वार्ता कर्णनोद्यत् गुरुदुरुजवः सम्पाति वाक्य प्रोक्तिर्नार्नोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वद्वार्ता कर्णनोद्यत् गुरुदुरुजवः सम्पाति वाक्य प्रोक्तिर्नार्नोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वद्वार्ता कर्णनोद्यत् गुरुदुरुजवः सम्पाति वाक्य प्रोक्तिर्नार्नोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वद्वार्ता कर्णनोद्यत् गुरुदुरुजवः सम्पाति वाक्य प्रोक्तिर्नार्नोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते